ओं शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। निधाय हृदयविश्वेशं विधाय गुरुवन्दनं बालानां सुखबोधाय क्रियते तर्कसङ्ग्रहः अखिलागमसञ्चारि श्रीकृष्णाख्यं परं महः ध्यात्वा गोवर्धनसुधीस्तनुते न्यायबोधिनीम्। इदानीं बुद्धिप्रभृति पठनीयं खलु। सर्वव्यवहारहेतुर्ज्ञानं बुद्धिः इति अस्ति। सर्वव्यवहारहेतुर्ज्ञानं बुद्धिः सा द्विविधा स्मृतिरनुभवश्चेति इति। बुद्धेर्लक्षणमाह सर्वव्यवहारेति। व्यवहारः शब्दप्रयोगः। व्यवहारो नाम शब्दप्रयोगः इति। तस्यैव इतोपि विवरणं कर्तव्यं चेत् ज्ञानजनकशब्दप्रयोगः, न केवलं शब्दप्रयोगः किन्तु यः ज्ञानं जनयति। नाम कथम् इदानीं मया व्यवह्रियते चेत् भवतां ज्ञानं जायते, अतः भवदीयज्ञानजनकशब्दप्रयोगः मया क्रियते इत्यतः मया व्यवह्रियते अथवा मया व्यवहारः क्रियते इति वा तत्र भवति प्रतीतिः। अतः अन्यनिष्ठज्ञानजनकशब्दप्रयोगः यथा अन्यस्मिन् भवति तदा व्यवहारः इति तत्र संज्ञा भवति। इदानीं पश्यन्तु कथमस्ति अत्र। इदानीं मया यद् ज्ञायते तदेव वक्तुं शक्यते। इदानीं मया पूर्वं इयं न्यायबोधिनी पठिते इति कृत्वा मया पाठयितुं शक्यते, अन्यथा पूर्वज्ञानाभावे मया वक्तुं नैव शक्यते। इदानीं मया बहु नैव ज्ञायते, मेटलर्जि वा भवतु यत्किञ्चित् यत् बहु मया नैव ज्ञायते तत् सर्वं मया पाठयितुं नैव शक्यते। किमर्थम्? अथवा तस्मिन् विषये मया वक्तुं वा नैव शक्यते। किमर्थं? तस्य मम तत्र ज्ञानं नास्ति, पूर्वतनीयं ज्ञानं मम नास्ति। अतः अत्र एकः नियमः, अर्थं बुद्ध्वा शब्दरचना। किम् अर्थं बुद्ध्वा शब्दरचना? कदापि वा भवतु शब्दप्रयोगः भवद्भिः क्रियते। शब्दप्रयोगः इत्यस्य कः आशयः? व्यवहारः। किञ्चित् वक्तव्यम् इत्युक्तौ तत्र पूर्वं ज्ञानं, नाम अस्माभिः तत् कदाचित् सम्यक् ज्ञायते। किम्? अस्माभिः पूर्वम् अर्थज्ञानम् अपेक्षितं, तदुत्तरमेव तस्मिन् विषये अस्माभिः किमपि वक्तुं शक्यते इति कदाचित् ज्ञायते, बहुत्र तावत् नैव ज्ञायते। किमर्थं? बहु अभ्यासः अस्ति अस्माकमिति कृत्वा बहूनां शब्दप्रयोगानां करणे, नाम यदा क्रियते शब्दप्रयोगः अस्माभिः तदा बहु नैव विचार्यते अस्माभिः। किन्तु अवश्यं तत्र यदि विचारः क्रियते चेत्, नाम कथं मया शब्दप्रयोगः क्रियते, कस्मिन् विषयः मया उच्यते इत्येवं रूपेण भवद्भिः यदि विचारः क्रियते तर्हि तत्र तदानीं ज्ञातुं शक्यते, ओ सत्यं मया यद् नैव ज्ञायते तस्मिन् विषये मया नैव वक्तुं शक्यते। अतः तत्र अर्थं बुद्ध्वा शब्दरचना, कदापि वा भवतु शब्दरचना क्रियते चेत् तत्र अर्थं बुद्ध्वा शब्दरचना क्रियते अस्माभिः। तदेव अत्रापि ज्ञानं विना शब्दप्रयोगः असम्भवात्। शब्दप्रयोगरूप व्यवहार ज्ञानस्य लक्षणम्। इदानीं ज्ञानस्य तर्हि किं कीदृशी स्थितिरस्ति इत्युक्तौ, शब्दप्रयोगस्य प्राक् अपेक्षितं किम् इत्युक्तौ ज्ञानम् अपेक्षितं। कथं? नियमेन अपेक्षितं, यथा कथञ्चित् न। यदा पूर्वं कदाचित् उक्तं, नियमेन यत् पूर्वम् अपेक्षते तत् किं भवति? कारणं भवति। कार्यनियतपूर्ववृत्तिकारणम् इति पूर्वम् उक्तं कदाचित् मया। तथा च यत्किञ्चित् कार्यं भवति ततः प्राक्षणे नियमेन यदस्ति तत् कारणं भवति। तर्हि शब्दप्रयोगस्य प्राक्षणे नियमेन ज्ञानम् अपेक्षते। अतः शब्दप्रयोगरूप व्यवहारकारणत्वं इदानीं ज्ञाने अस्ति। तर्हि अत्र व्यवहारहेतुत्वम् इत्येव वक्तुं शक्यते खलु। सर्वव्यवहारहेतुत्वम् इति कुतो उक्तम्? सर्वव्यवहारहेतुः ज्ञानं बुद्धिः इत्युक्तम्। अत्र तर्हि लक्षणं कथं पर्यवसति? सर्वव्यवहारहेतुत्वे सति ज्ञानत्वम् इति लक्षणं पर्यवसति। अत्र इदानीं सर्वव्यवहारः इति व्यवहारे सर्वत्वं विशेषणं दत्तम् इत्यर्थः। तर्हि सर्वेषां व्यवहाराणां कारणीभूतं यत् ज्ञानत्वं
सा बुद्धिर्भवति इत्युच्यते। सर्व इति किमर्थम् इति निवेश्यते चेत् यत्किञ्चित् व्यवहारम् आदाय इदानीं घटः इति व्यवहारः स्वीकृतः, इदमपि ज्ञातम्। अत्र यथा वा अर्थं बुद्ध्वा शब्दरचना इत्यनेन ज्ञानस्य व्यवहारकारणत्वमस्ति, तद्वदेव व्यवहारं प्रति व्यवहर्तव्यस्य कारणत्वम् इत्यपि कश्चन नियमः। व्यवहारं प्रति व्यवहर्तव्यस्य कारणत्वम्। इदानीम् अस्माभिः संख्या प्रभृतिषु कथं लक्षणमस्ति? एकत्वादि व्यवहारहेतुः संख्या, मानव्यवहारासाधारणं कारणं परिमाणं, प्रसक्तव्यवहारहेतुः पृथक्त्वं, व्यवहारहेतु इत्येवं रीत्या सर्वत्र पश्यन्तु व्यवहारहेतुत्वं कुत्रोक्तम्? एकत्वादि व्यवहारहेतुः कुत्र? व्यवहर्तव्ये। व्यवहर्तव्यं नाम किं? व्यवहारविषये। नाम व्यवहारेण यद् ज्ञानं जायते तत्र कः विषयः? इदानीम् अयमेकः इत्यादि व्यवहारे कः विषयः इत्युक्तौ संख्याविषयः। अतः इदानीं विषयः नास्ति चेत् तद्घटितव्यवहारः सम्भवति वा? इदानीं कथमस्ति? इदानीं खपुष्पम् इति ज्ञायते वा? खपुष्पं नाम कुत्र आकाशे पुष्पं भवति वा? खं नाम आकाशः। आकाशे पुष्पमस्ति वा? नास्ति। अनन्तरं किं वन्ध्यायाः सुतः भवति वा? वन्ध्या नाम ज्ञायते? यस्य सन्तानोत्पत्तिक्षमता नास्ति सा भवति वन्ध्या। तर्हि वन्ध्यायाः सुतः सम्भवति वा? न सम्भवति। एते पदार्थाः नैव विद्यन्ते। एते पदार्थाः नैव विद्यन्ते। अतः एव तेषां विषये व्यवहारः वा ज्ञानं वा किमपि नास्ति अस्माकम्। एवं रीत्या यदि विषयः एव नास्ति, इदानीं पश्यन्तु, अत्र घटोऽस्ति इति भवता उच्यते चेत् अत्र घटोऽस्ति इति यदा घटः अस्ति तदैव खलु वक्तुं शक्यते। एवं रूपेण व्यवहारं प्रति व्यवहर्तव्यस्य कारणत्वम् इत्यपि अस्ति। इदानीम् अर्थं बुद्ध्वा शब्दरचना इत्यनेन ज्ञानस्य कारणत्वम् अवगतं, व्यवहारं प्रति व्यवहर्तव्यस्य कारणत्वम् इति न्यायेन विषयस्यापि कारणत्वम् अवगतं, व्यवहारविषयस्यापि व्यवहारकारणत्वम् अवगतम्। इदानीं यदि व्यवहारे बुद्धेः लक्षणे नाम ज्ञानलक्षणे यदि व्यवहार सर्वशब्दः नैव प्रयुज्यते अथवा व्यवहारे सर्वत्वं विशेषणं न दीयते तर्हि कथं भवति लक्षणं? व्यवहारहेतुः इति भवति। व्यवहारहेतुः कः? व्यवहर्तव्यः। व्यवहारहेतुः व्यवहर्तव्यः। तथा च घट इति व्यवहारहेतुः कः इत्युक्तौ यथा वा ज्ञानं तद्वदेव घटोऽपि। घटः इति व्यवहारं प्रति अर्थं बुद्ध्वा शब्दरचना इति न्यायेन घटविषयकं ज्ञानं कारणम्। व्यवहारं प्रति व्यवहर्तव्यस्य कारणत्वम् इति न्यायेन घटस्यापि कारणत्वम् अस्ति। अतः घटे अतिव्याप्तिः स्यात्। व्यवहार इदानीं ज्ञानलक्षणस्य घटे अतिव्याप्तिः स्यात् इत्यतः सर्वशब्दः तत्र उपात्तः। किं? घट इति व्यवहारहेतुभूत घटे अतिव्याप्तिवारणाय सर्वेति। कालं पुनः कालः अपि साधारणं कारणम् इति उक्तम्। कालः अपि साधारणं कारणम् इत्युक्तं। सर्वव्यवहारहेतुत्वे सति गुणत्वम् इति लक्षणं स्थापयन्तु। तर्हि गुणत्वं यदि निवेश्यते तर्हि पुनः काले अतिव्याप्तिः। सर्वव्यवहारकारणत्वं सकलकार्यकारणत्वं साधारणं कारणं कालः भवति इत्यतः काले अतिव्याप्तिः स्यात् इत्यतः तत्र गुणत्वम् इति विशेषणं। विशेष्यमित्युक्तं ज्ञानं विना शब्दप्रयोगासंभवात् शब्दप्रयोगरूपव्यवहारहेतुत्वं ज्ञानस्य लक्षणं। व्यवहारहेतुत्वं ज्ञानस्य लक्षणं। घट इति व्यवहारहेतुभूत घटे अतिव्याप्तिवारणाय सर्वेति, काले अतिव्याप्तिवारणाय विशेष्यम्। अतः विशेष्यदलं तत्र निवेशितम्। एतावता अत्र ज्ञातव्याः अंशाः के? अर्थं बुद्ध्वा शब्दरचना, व्यवहारं प्रति व्यवहर्तव्यस्य कारणत्वं, कालेश्वरादृष्टदिशां साधारणं कारणत्वम् इत्येतत् त्रयम् आदाय अत्र दलसार्थक्यं वक्तुं शक्यते। तदुत्तरं किमस्ति?
इदं च ज्ञानं द्वेधा अथवा बुद्धिः ज्ञानम् इति समानमेव। तत्र सा द्विविधा बुद्धिः द्विविधा स्मृतिः अनुभवश्च इति। स्मृत्याकारका बुद्धिः अनुभवाकारिका च बुद्धिर्भवति। स्मृतिर्नाम का इति चेत् संस्कारमात्रजन्यं ज्ञानं स्मृतिः इति उच्यते। अत्रापि मात्रशब्दः आगतः। तर्हि कथं भवति? संस्कारेतर अजन्यत्वे सति संस्कारजन्यत्वम् अथवा संस्कारजन्यत्वे सति संस्कारेतर अजन्यत्वे सति ज्ञानत्वं स्मृतेर्लक्षणम् इति उच्यते। वस्तुतः पूर्वत्र ज्ञानत्वम् अभवत्। इदानीं कथमस्ति संस्कारेति? अत्र संस्कारः नाम कः इति आदौ किञ्चित् ज्ञातव्यमस्ति। इदानीं पश्यन्तु, कस्य विषयस्य स्मरणम् अस्माकं भवति? कस्य विषयस्य स्मरणम् अस्माकं भवति? यः अनुभूतः अथवा ज्ञातः। अनुभूत नाम पूर्वं ज्ञातस्यैव स्मरणं भवति, अन्यथा तत् स्मरणमिति नोच्यते। अतः पूर्वम् अनुभवः अपेक्षते। अतः अनुभूतस्यैव पदार्थस्य स्मरणं। किन्तु जन्म प्रभृति एतावत् पर्यन्तं कति विषयाः अनुभूताः भवद्भिः? एवं वक्तुं शक्यते, एवं खलु? बहवः विषयाः सन्ति तत्र। तर्हि सर्वं किमर्थं नैव स्मर्यते? अवगतः वा मम प्रश्नः? अनुभवं विना स्मरणं न सम्भवति। एवं यद्यदनुभूतं तत्सर्वं सर्वदा स्मर्यते वा? न स्मर्यते। अनन्तरं यदनुभूतं तत् अनन्तरं कथं स्मर्यते? अनुभूतस्य स्मरण अनुभवस्य स्मरणस्य च समयभेदः भवति। यद् इदानीम् अनुभूतं तद् इदानीमेव मया स्मर्यते इति न। स्मरणं नाम यदा कदापि भवितुमर्हति। तर्हि अनुभवस्मरणयोः एककालिकत्वमपि नास्ति। नाम समानकाले एव अनुभवः तदुत्तरम् अवश्यं स्मरणं भवेत् इत्यपि नियमः नास्ति। तर्हि किं कर्तव्यं? तत्र मध्ये किञ्चित् अपेक्षते इत्याशयः। नाम अनुभवः जातः, तेन किञ्चित् मध्ये एकमस्ति यद् रक्षति। बैंक डिपॉजिट वत् भवता अर्जितं धनं व्ययः क्रियते। अर्जनं व्ययः इति व्ययः यदा कदापि कर्तुं शक्यते। तर्हि मध्ये किं क्रियते? बैंक मध्ये स्थाप्यते। तादृशम् इदानीम् अनुभवेन किं भवति इत्युक्तौ संस्कारः इति कश्चन गुणः उत्पद्यते। भावना इति शब्देनापि सैवोच्यते। इदानीं धर्माधर्म संस्काराः 24 गुणाः इत्यत्र 24 गुणेषु संस्कार शब्देन यः प्रयुक्तः तत्रापि पुनः सः संस्कारः त्रिविधः। वेगः, भावना, स्थितिस्थापकश्चेति इत्यनेन त्रिविधः। तत्र भावना शब्देन यः उच्यते सः भवति संस्कारः। नाम अयमपि आत्मन्येव विद्यते। संस्काररूपगुणोऽपि आत्मन्येव विद्यते। यथा वा अनुभवः, स्मृतिः इदं किम् आत्मनि विद्यते, तद्वत् संस्कारोऽपि आत्मनि विद्यते। इदानीं मया घटः दृष्टः, अतः मम घटविषयकं प्रत्यक्षं जातं, नाम मम अनुभवः जातः। प्रत्यक्षम् अत्र अनुभवः। अनुभवशब्देन प्रत्यक्षं स्वीकुर्वन्तु। तर्हि घटप्रत्यक्षं जातं, तत् पुनः क्षणद्वयमेव तिष्ठति। घटप्रत्यक्षमपि क्षणद्वयमेव तिष्ठति। तर्हि तन्नष्टं। तर्हि मया पुनः घटः कथं स्मर्यते? स एव घटः कथं स्मर्यते इति चेत् तादृश घटविषयकप्रत्यक्षेण पुनः घटविषयकमेव किं घटविषयकः एव संस्कारः उत्पद्यते तेन अनुभवेन। सः संस्कारस्ततस्तिष्ठति तथा। इदानीं मया पूर्वं पृष्टं खलु, यद्यदनुभूतं तत्सर्वं कुतो न सर्वदा स्मर्यते इत्युक्तौ स्मरणार्थं किञ्चित् कारणम् अपेक्षते। इदानीम् अस्माभिः परीक्षायां यत् परीक्षा प्रश्नपत्रे यत् पृष्टं तदेव किमर्थं स्मृत्वा लिख्यते? बहु अनुभूतं, कदाचित् न स्मर्यते इत्यन्यत्। किन्तु तत्र यत्नः कुत्र क्रियते अस्माभिः? अथवा तत्र प्रश्नपत्रं कीदृशं जातम्? इदानीं प्रश्नसम्बद्धमेव अर्थं स्मारयति। तर्हि किं जातं? भवतां संस्कारः अस्ति, समाधानविषयकसंस्कारः अस्ति, अन्यथा समाधानं नैव लिखितुं शक्यते। समाधानम् अनुभवात्मकं नास्ति। यत् न ज्ञातं तन्नैव लिखितुं शक्यते। अतः यदा पाठ्यते अथवा यदा पठ्यते तदा अनुभवः जायते, तेन संस्कारोऽपि जायते।
एवं प्रश्नपत्रदर्शनं तत्र उद्बोधकम् इत्युच्यते। नाम तत् किं करोति संस्कारम् ओ भो अयं संस्कारः कार्यं करोति इग्निशन् इत्युच्यते खलु तद् इग्नैट् करोति ट्रिगर् इत्युच्यते। अतः यः संस्कारः अपेक्षितः सः एव संस्कारः उद्बुद्धः भवति। तेन यः संस्कारः अस्ति तस्यैव नाम यद् विषयकः संस्कारः अस्ति तद्विषयकमेव स्मरणम् उत्पद्यते। इदानीं पृथिवीलक्षणं किं यथा इदं पृथिवीलक्षणं लिखन्तु इति न्यायबोधनीयम् अनुसृत्य रूपलक्षणं लिख्यताम् इति किमपि अस्ति। तदानीं पठितं रूपलक्षणं तत् संस्काररूपेण तिष्ठति। इदानीम् अनेन प्रश्नेन प्रश्नकरणेन तद् उद्बुद्धं भवति। तदानीं भवता यद्यत् स्मर्यते तत्सर्वं लिख्यते इत्येवं रूपेण अस्ति। तर्हि इदानीं किं जातं स्मृतिः यः अस्ति तस्य अत्यन्तम् अपेक्षितं किमित्युक्तौ स्मृतेः अपेक्षितः अंशः कः इत्युक्तौ संस्कारः। अतः संस्कार स्मृतेः कीदृशं किं तत्र लक्षणम् इति भवति इत्युक्तौ संस्कारमात्रजन्यत्वम् इति भवति। तर्हि संस्कारमात्रजन्यत्वं नाम संस्कारजन्यत्वे सति संस्कारेतर अजन्यत्वे सति ज्ञानत्वम् इति स्मृतेः लक्षणं भवति। समन्वयस्तु घटादिस्मृतौ सम्भवति। घटविषयकसंस्कारेणैव घटविषयकः स्मृतिः विषयिका स्मृतिर्जायते तदितरेण नैव जायते इत्यर्थः। अत्र बहिरिन्द्रियाजन्यत्व विशिष्ट संस्कार जन्यत्व विशिष्ट ज्ञानत्वं स्मृतेर्लक्षणम् इति लक्षणं दत्तं। किं बहिरिन्द्रिय अजन्यत्व विशिष्ट इति दत्तं। यथा वा रूपलक्षणं यदि स्मर्यते तर्हि तत्र किमित्युक्तं त्वगिन्द्रिय त्वाच प्रत्यक्ष विषयत्वे सति चाक्षुष प्रत्यक्ष विषयत्वम् इत्युक्तम्। त्वगिन्द्रियजन्य प्रत्यक्ष विषयत्वे सति चक्षुरिन्द्रियजन्य प्रत्यक्ष विषयत्वम् इत्युक्तम्। किमर्थं तथा उक्तं? चक्षुर्भिन्नेन्द्रियं त्वगिन्द्रियमेव तत्र भवति। त्वगिन्द्रियेणैव किञ्चित् समानविषयक प्रत्यक्षं ज्ञानं तत्र भवितुमर्हति इति तथा तत्र उक्तमासीत्। तद्वदेव प्रकृतेपि संस्कारेतर अजन्यत्वमित्यस्य बहिरिन्द्रिय अजन्यत्वमित्यर्थः क्रियते। तत् किमर्थमित्यग्रे पश्यामः। इदानीं संस्कारजन्यत्व विशेषण अनुपादाने अनुभवे अतिव्याप्तिः इति नाम संस्कारजन्यत्वम् इति न निवेश्यते, केवलं ज्ञानत्वमित्येव निवेश्यते चेत् स्मृतिलक्षणस्य अनुभवे अतिव्याप्तिः। अतः यतः अनुभवः अपि ज्ञानात्मक एव, अनुभवः अपि ज्ञानात्मकः एव। अतः अनुभवे अतिव्याप्तिः। अतः संस्कारजन्यत्वं निवेशितम्। अनुभवः केन जायते? इन्द्रियेण जायते। अतः तत्र अनुभवे नातिव्याप्तिः इति। संस्कारजन्यत्व विशेषण अनुपादाने अनुभवे अतिव्याप्तिरतस्तद्वारणाय तदुपादानम्। संस्कारध्वंसे अतिव्याप्तिवारणाय विशेषं। तर्हि संस्कारजन्यत्वमित्येव भवतु, संस्कारजन्यत्वमेव भवतु, ज्ञानत्वमिति मास्तु इति चेत् संस्कारध्वंसे अतिव्याप्ति। अयं नूतनः विषयः। संस्कारध्वंसे, संस्कारजन्यत्वं कुत्र अस्ति? संस्कारध्वंसे अस्ति। अत्र एकः नियमः भवति, ध्वंसं प्रति प्रतियोगिनः प्रतियोगित्वेन कारणत्वं। किं? ध्वंसं प्रति प्रतियोगिनः प्रतियोगित्वेन कारणत्वम् इति कश्चन नियमः। इदानीं घटः ध्वस्तः, एकः घटः अस्ति, सः ध्वस्तः। इदानीं तत्र ध्वंसं प्रति मुख्यं किमपेक्षते? आदौ मुख्यं किमपेक्षते? आदौ घटः तत्र भवतु। आदौ किमपेक्षते? घटः अपेक्षते। अतः ध्वंसं प्रति प्रतियोगिनः, यथा वा इदानीं मुद्गरपातेन घटः नष्टः इति चिन्त्यताम्। मुद्गरपातेन घटः नष्टश्चेदपि तत्र मुख्यं किं भवति? मुद्गरेण अपि घटस्य अभावे घटस्य नाशः सम्भवति वा? नैव सम्भवति। अतः यथा वा मुद्गरपातस्य तत्र कारणत्वम् अस्ति घटनाशे, घटस्यापि कारणत्वम् अस्ति, किन्तु घटस्य तावत् इतोपि कारणत्वं मुख्यमस्ति, यतः घटं विना घटनाशः एव न सम्भवति। अतः ध्वंसं प्रति प्रतियोगिनः प्रतियोगित्वेन कारणत्वम् इत्युच्यते। प्रतियोगित्वेन इत्यंशस्य इदानीम् अपेक्षा नास्ति।
ध्वंसं प्रति प्रतियोगिनः कारणत्वम् इत्यस्ति। तर्हि इदानीं संस्कारध्वंसः, घटध्वंसं प्रति घटः कारणत्वं, घटस्य कारणत्वं, तर्हि संस्कारध्वंसं प्रति संस्कारस्य कारणत्वं। संस्कारस्य कारणत्वं चेत् कथं भवति? संस्कारजन्यत्वं संस्कारध्वंसे अस्ति वा न वा? अस्य कारणत्वे तस्य जन्यत्वमेव खलु। ध्वंसं प्रति संस्कारध्वंसं प्रति संस्कारस्य कारणत्वे संस्कारध्वंसे किमस्ति? संस्कारजन्यत्वमस्ति। इदं कारणं चेत् तत् कार्यं खलु। कार्यं नाम जन्यम्। इदं जनकं जातं, तत् जन्यं जातं। तर्हि संस्कारध्वंसे संस्कारजन्यत्वम् आगतम्। अनेन न्यायेन किं? ध्वंसं प्रति प्रतियोगिनः कारणत्वम् इति न्यायेन। अतः संस्कार किम्? अतः ज्ञानत्वम् इत्यपि निवेशनीयम्। इदानीं ज्ञानत्वं कुत्र अस्ति? ध्वंसे नास्ति। ज्ञानत्वं ध्वंसे नास्ति, अतः ध्वंसस्य वारणं जातम्। संस्कारध्वंसे अतिव्याप्तिवारणाय विशेष्यं, विशेष्यं नाम संस्कारजन्यत्वं, क्षम्यतां ज्ञानत्वं, ज्ञानत्वम् इति विशेष्यं। ध्वंसं प्रति प्रतियोगिनः कारणत्वात् संस्कारध्वंसेऽपि संस्कारजन्यत्वस्य सत्वात्। संस्कारध्वंसेऽपि संस्कारजन्यत्वं केन न्यायेन? ध्वंसं प्रति प्रतियोगिनः कारणत्वम् इति न्यायेन। एतावता जातं। संस्कारेतर अजन्यत्वम् इत्यंशः अवसितः एतावत्। स तत् किमर्थं निवेश्यते? संस्कारजन्यत्वे सति ज्ञानत्वम् इत्येतावदेव भवतु इति चेत् तर्हि कुत्र अतिव्याप्तिः? प्रत्यभिज्ञायाम् अतिव्याप्तिरित्युच्यते। प्रत्यभिज्ञा, प्रत्यभिज्ञा इति कदापि श्रुतं वा पूर्वं? नास्ति वा? प्रत्यभिज्ञा इदानीं मया कदाचित् कश्चित् पुरुषः अन्यत्र दृष्टः। इदानीम् अनन्तरम् अहं साक्षात् इदानीम् अथवा इदानीं भवन्तु भवतां सर्वेषां दर्शनं मम तु प्रारम्भात् अनेनैव माध्यमेन अस्ति, आन्लैन् माध्यमेनैव दृश्यते। यदा भवन्तः पुनः साक्षात् कदाचित् आगच्छन्ति, विद्यापीठं विश्वविद्यालयं प्रति आगच्छन्ति, तर्हि मम किं ज्ञायते? ओ अयमेव सोऽयं चिन्मयः सेयं सिम्रन् इति मम किञ्चित् ज्ञानं जायते। मया यत् पूर्वम् आन्लैन् मध्ये दृष्टः अथवा दृष्टा वा सेवेयम् अस्ति, सा एव इयम् अथवा सः एव अयम् इति प्रत्ययः भवति। तदेवेदम् अथवा यत्किञ्चित् अस्ति, यत्किञ्चित् वस्तु भवति, तद्भवतां प्रायः बाल्यावस्थायां तेन बहु क्रीडितं स्यात्, अन्यत्र क्वचित् स्थापितं, बहोः कालानन्तरं तत् कदाचित् दृष्टं, भोः इदमेव मया पूर्वं मया बाल्यावस्थायाम् अनेन बहु क्रीडितम् आसीत् इति भवताम् एकं ज्ञानं जायते। तर्हि किं? तद् यद् मया पूर्वं क्रीडितं तदेवेदं वस्तु, तदेवेदं वस्तु इति। इदानीं तत्र पश्यन्तु, अंशद्वयमस्ति। सः एव अयं। सः इत्यनेन किमुच्यते? सः इत्यनेन पूर्वं दृष्टः नाम स्मरणं, सः इत्यनेन स्मरणम्। अयम् इत्यनेन इदमः प्रत्यक्षगतम् इति उच्यते। नाम अयं शब्दः कदा भवति? यदा पुरोवर्ति भवति पदार्थः, तदा एव पुरुषः, तदा एव अयं शब्दः प्रयुज्यते। तथा च तत्र इन्द्रियसम्बन्धः अपेक्षते, तत्र इन्द्रियसम्बन्धः अपेक्षते। तर्हि किं जातं? प्रत्यभिज्ञायाम् अंशद्वयं भवति, एकं भवति स्मरणम्, अपरं भवति प्रत्यक्षम्। तर्हि सोऽयं देवदत्तः इत्यादि स्थलेषु प्रत्यभिज्ञायाम् इयं नाम प्रत्यभिज्ञा, प्रत्यभिज्ञायाः स्वरूपम् एवं भवति, प्रतीतिरपि एवं भवति। सोऽयं सेयं तदेवेदम् इत्येवं रीत्या भवति। तर्हि अत्र सः इत्यंशेन स्मृतिः, इदमित्यंशेन च प्रत्यक्षम् उच्यते। तर्हि अत्र किं जातं? स्मृतिः, स्मृतौ किं कारणं? संस्कारः कारणम् इत्युक्तं। तर्हि संस्कारजन्यत्वं तत्र आगतम्, संस्कारजन्यत्वं तत्र आगतम्। तर्हि संस्कारजन्यत्वम् इदं प्रत्यभिज्ञा च ज्ञानस्य ज्ञानमेव इत्यतः तत्र ज्ञानत्वमपि अस्ति। तर्हि संस्कारजन्यत्वे सति ज्ञानत्वम् इति द्वयमपि अस्ति इत्यतः तत्र अतिव्याप्तिः। अतः संस्कारेतर अजन्यत्वम् इत्युच्यते। तस्य अर्थः कः? बहिरिन्द्रियाजन्यत्वम् इत्युच्यते। बहिरिन्द्रियजन्य प्रत्यक्ष बहिरिन्द्रियजन्यत्वाभावः, बहिरिन्द्रियनिष्ठ जनकता निरूपित जन्यत्वाभावः, बहिरिन्द्रिय अजन्यत्वम् इत्ययमप्यंशः निवेश्यते। प्रत्यभिज्ञायां बहिरिन्द्रियजन्यत्वमेव अस्ति, यतः अयमंशः प्रत्यक्षं खलु। प्रत्यक्षं चेत् तत्र बहिरिन्द्रियेणैव जायते।
इदानीम् अत्र आशंका भवति इदानीं बहिरिन्द्रिय अजन्यत्वम् इति किमर्थम् उच्यते संस्कारेतर अजन्यत्वं खलु वक्तव्यं मात्रशब्देन अर्थः कथं लभ्यते संस्कार मात्रजन्यनाम संस्कारजन्यत्वे संस्कारेतर अजन्यत्वम् इति खलु वक्तव्यं तर्हि किमर्थं तं संस्कारेतर अजन्यत्वम् इत्यस्य बहिरिन्द्रियजन्यत्वम् इत्यर्थः उच्यते इति चेत् अत्र रूपलक्षणे यथा वा फलितः अर्थः एवं रीत्या इति रूपेण उच्यते तद्वन्न नाम तस्य कः आशयः रूपलक्षणे कथम् उक्तं त्वगिन्द्रियजन्य प्रत्यक्षविषयत्वे सति चक्षुरिन्द्रियजन्य प्रत्यक्षविषयत्वम् इति किमर्थम् उक्तं चक्षुर्भिन्नेन्द्रियजन्य प्रत्यक्ष अविषयत्वम् इत्यत्र चक्षुर्भिन्नं किमिन्द्रियं स्यात् इति चेत् त्वगिन्द्रियमेव ग्रहीतुं शक्यते अन्यस्य ग्रहणं न सम्भवति इत्याशयेन तत्र उक्तं किन्तु प्रकृते तथा नास्ति बहिरिन्द्रियाजन्यत्वमित्यर्थवर्णने असम्भववारकत्वमपि अत्र प्रयोजनम् उच्यते कथम् इति चेत् यदि बहिरिन्द्रियाजन्यत्वमिति नोच्यते तर्हि मात्रशब्देन कः अर्थः प्रयुज्य भवति कः अर्थः भवति तत्र संस्कारेतर अजन्यत्वमित्यर्थो भवति संस्कारजन्यत्वे संस्कारेतर अजन्यत्वे सति गुणत्वमिति खलु भवति तर्हि असम्भवः एव स्यात् किमर्थम् इति चेत् स्मृतिः इदानीं आत्मनि जायमानानां योग्य गुणानां प्रत्यक्षे तस्य कः आशयः ज्ञान सुख दुःख इच्छा द्वेषाणाम् उत्पत्तौ तेषाम् अनुभवे च किं कारणं मनः तत्र कारणं मनः अपि इन्द्रियमस्ति अन्तरिन्द्रियमेकं मनः अस्ति अहं जानामि अहं स्मरामि इत्यादिषु किं कारणं तत्र मनः कारणम् एवं इदानीं मनः विना ज्ञानमेव नोत्पद्यते इदानीं स्मृतौ संस्कारजन्यत्वमिव मनोजन्यत्वमपि अस्ति अत एव संस्कारजन्यत्वमिव मनोजन्यत्वमपि अस्ति यदि संस्कारेतर अजन्यत्वमिति अर्थः उच्यते तर्हि संस्कारेतरत् मनः संस्कारेतरन् मनः मनोजन्यत्वमेव स्मृतौ अस्ति इत्यतः संस्कारेतर अजन्यत्वरूपं दलं नास्ति इत्यतः असम्भवः एव दोषः स्यात् असम्भवो नाम किमुक्तं लक्ष्यमात्रे कुत्रापि लक्षणस्य असत्वं लक्ष्यं प्रकृते स्मृतिः लक्ष्यास्मृतिः तत्र संस्कारेतर जन्यत्वमेव अस्ति इत्यतः संस्कारेतर अजन्यत्व घटितं यल्लक्षणं स्मृतेः तत्र नास्ति इत्यतः तत्र असम्भवः रूपः दोषः स्यात् इत्यतः मात्रशब्दस्य यथाश्रुतार्थवर्णनम् अकृत्वा नाम संस्कारेतराजन्यत्वम् इत्यर्थम् अकृत्वा बहिरिन्द्रियाजन्यत्वम् इत्यर्थः क्रियते इदानीं मनः अन्तरिन्द्रियं बहिरिन्द्रियं न अतः बहिरिन्द्रिय अजन्यत्वम् इत्युच्यते चेत् मनोजन्यत्वम् अस्ति चेदपि दोषो नास्ति बहिरिन्द्रियाजन्यत्वं खलु उच्यते तेन प्रत्यभिज्ञायाः वारणमपि भवति प्रत्यभिज्ञायाः वारणं भवति समन्वयः अपि भवति इत्यतः मात्रशब्दस्य न तु संस्कारेतर अजन्यत्वम् इत्यर्थः अपि तु बहिरिन्द्रियाजन्यत्वमेव अर्थः भवति इत्युच्यते अवगतं वा इदं स्पष्टं न जातं कियत् पर्यन्तम् अवगतं तद्वा वक्तव्यम् ध्वंसे प्रतियोगिनः प्रतियोगित्वेन कारणत्वम् इत्येव पर्यन्तम् तर्हि लक्षणं कथमस्ति तावत्पर्यन्तं तत्र संस्कारजन्यत्व विशिष्टज्ञान संस्कारजन्यत्वे सति ज्ञानत्वम् इत्येतावत्पर्यन्तम् आगतम् संस्कारजन्यत्वे सति ज्ञानत्वम् इत्येतावत्पर्यन्तम् आगतम् एवम् उच्यते चेत् कुत्र प्रत्यभिज्ञापदार्थः अवगतो वा आम् प्रत्यभिज्ञा नाम किं तत्र स्मृतिरप्यस्ति नाम स्मृति निश्चय अनुभवयोः समाहारः भवति अंशतः स्मृतिः अंशतः प्रत्यक्षं चेत् सा भवति प्रत्यभिज्ञा अवगतम् तर्हि अंशतः स्मृतिरस्ति चेत् तत्र स्मृतिरस्ति इत्युक्तौ संस्कारजन्यत्वमस्ति इत्याशयः किन्तु स्मृत्यपेक्षया प्रत्यभिज्ञा अत्यन्तं भिन्ना सर्वांशे स्मृतिरस्ति खलु प्रत्यभिज्ञा अतः प्रत्यभिज्ञा स्मृत्यपेक्षया भिन्ना इति कृत्वा तत् अलक्ष्या सा अलक्ष्या भवति लक्ष्या न भवति किन्तु तत्र संस्कारजन्यत्वमपि अस्ति ज्ञानत्वमस्ति इत्यतः अतिव्याप्तिः तद्वारणाय किं निवेश्यते संस्कारेतर अजन्यत्वम् इति दलं निवेश्यते तावत्पर्यन्तम् अवगतम् तत्र प्रत्यभिज्ञायां संस्कारेतरत् किम् अपेक्षितं
इन्द्रियम् अपेक्षते। यतः अंशतः स्मृतिः अंशतः प्रत्यक्षम् इति खलु मया उक्तम्। प्रत्यभिज्ञानाम् आम् अंशतः स्मरणम् अंशतः प्रत्यक्षम्। तर्हि प्रत्यक्षं प्रति किं कारणम्? इन्द्रियं कारणम्। तर्हि प्रत्यभिज्ञायां संस्कारापेक्षया अन्यद् इन्द्रियमप्यपेक्षते। अतः इन्द्रियजन्यत्वम् अस्ति, अतः संस्कारेतरजन्यत्वम् अस्ति इत्यतः प्रत्यभिज्ञायाम् अतिव्याप्तिर्वार्यते। तर्हि इदानीं मया किमुच्यते, संस्कारेतर अजन्यत्वम् इत्येव वक्तुं शक्यते खलु, किन्तु ग्रन्थे किमुक्तं? बहिरिन्द्रियाजन्यत्वम् इति अर्थः उक्तः। संस्कारेतर अजन्यत्वम् इत्यस्य बहिरिन्द्रियाजन्यत्वम् इत्यर्थः किमर्थम् उक्तः इति चेत्, अत्र बहिरिन्द्रियाजन्यत्वम् इत्यर्थः नोच्यते चेत् ज्ञानसामान्यं प्रति मनः कारणं भवति इति पूर्वम् उक्तं मया। तर्हि आम् स्मृतिरपि ज्ञानमेव, अन्तरिन्द्रियम्। इदं च अन्तः जायमानं गुणः, किम् आत्मगतगुणः। सः केन ज्ञायते इत्युक्तौ मनोरूपेन्द्रियेणैव ज्ञायते। स्मरणं केन भवति? स्मरणं कीदृशं? मानसं प्रत्यक्षं भवति। स्मरणं मानसं प्रत्यक्षं भवति। तर्हि तत्र मनोजन्यत्वम् अस्ति वा न वा? स्मृतौ मनोजन्यत्वमप्यस्ति। तर्हि मया यदि संस्कारेतर अजन्यत्वम् इति यथावद् अर्थः वर्ण्यते चेत् किं भवति? संस्कारापेक्षया अन्यत् किं? मनः, मनोजन्यत्वमेव इदानीं स्मृतौ आगतम्। आम् संस्कारेतर मनोजन्यत्वमेव अस्ति इत्यतः संस्कारेतर अजन्यत्वं नास्ति इत्यतः असम्भवः एव स्यात्। कुत्रापि स्मृतौ संस्कारेतर अजन्यत्वं नास्ति, सर्वत्र संस्कारेतर मनोजन्यत्वस्य सत्त्वात्। अतः किं क्रियते? तस्य अर्थवर्णनं बहिरिन्द्रियाजन्यत्वम् इत्युच्यते। बहिरिन्द्रिय अजन्यत्वम् अजन्यत्वम् वर्ण्यते। एका शङ्का अस्ति अत्र। संस्कार मात्रजन्यविषये प्रत्यभिज्ञापनविषये बहिरिन्द्रिय बहिरिन्द्रिय साधनमपि अस्ति इति मम भाति। तदेव उच्यते, तस्यापि वारणं भवति। बहिरिन्द्रियजन्यत्वेन प्रत्यभिज्ञायाम् अस्ति, अस्तु बहिरिन्द्रिय अजन्यत्वं नास्ति तत्र। अस्तु तेन प्रत्यभिज्ञायामपि अतिव्याप्तिर्वार्यते, एवम् असम्भवोऽपि वार्यते। अवगतम्। तर्हि इदानीं किं जातं? मनो इन्द्रियजन्यत्वात् स्मृतेः संस्कारेतर अजन्यत्वम् इत्यर्थः वर्ण्यते चेत् असम्भवरूपो दोषः, तद्वारणार्थं बहिरिन्द्रियाजन्यत्वम् इत्यर्थः वर्ण्यते। तर्हि मनः कीदृशमिन्द्रियम्? अन्तरिन्द्रियं, न तु बहिरिन्द्रियम्। अतः बहिरिन्द्रियाजन्यत्वम् इत्युक्तौ प्रत्यभिज्ञायाम् अतिव्याप्तिर्वार्यते, असम्भवरूपदोषोऽपि नास्ति। तर्हि कथं लक्षणं पर्यवसितं? संस्कारजन्यत्वे सति बहिरिन्द्रिय अजन्यत्वे सति ज्ञानत्वम् इति स्मृतेर्लक्षणं सञ्जातम्। अवगतः वा? आम् महोदय। पुनः एकवारं शृण्वन्तु। यदि इतस्ततः किञ्चित् कन्फ्यूजन् भवति चेत् एकवारं शृण्वन्तु। किमपि नास्ति, तत्र दलानि स्थापनीयानि, पायिण्ट्स् वदेव। तथा क्रियते चेत् इतोपि स्पष्टम् अवगम्यते अस्माकं कथमस्ति अवगमनः इति। तर्हि पुनः श्वः 12 वादने मिलामः। आम् महोदय।